इन्द्रद््युङ्नपाण्ड्यखण्डाधिराज त्वद्भक्तात्मा चन्दनाद्रौ कदाचे त्वत्सेवायामग्नधीरानुलोके नैवागस्त्यं प्राप्तमादित्यकामम् कुम्भोद्भूतिसम्भृद क्रोधभार स्तब्धात्मा त्वं हस्तिभूयं भजेति शक्त्वाधैनं प्रत्यगात्सोऽपिलेभे हस्तीन्द्रत्वं त्वस्मृतिव्यक्तिधन् दुग्धाम्बोधेर्मध्यभाजित्रिकूडे क्रीडन् शैले यूथपोऽयं वशाभे। सर्वा जतु नत्यवर्तिष्टशक्त्या त्वद्भक्तानां पुत्र नोत्कर्षलाभ स्वे स्थेन दिव्यदेशत्वशक्त्या सोऽयं खेदानाप्रजानं कदाचित् शैलप्रान्ते घर्मतान्तः सरस्या यूधैः सार्धं त्वत्प्रणुन्नोऽभिरेमे ग्राही ग्राहीभूतस्तज्जले वर्तमान जग्राहयनं हस्तिनं पाददेशे शान्त्यर्थं हि शान्तिदोषि स्वकाना त्वत्सेवाया वैभवात् दुर्निरोधं युध्यन्तं तं वत्सराणां सहस्रम् प्राप्ते काले त्वत्पदैकाग्रसिद्धे नक्राक्रान्तं हस्तिवर्यं व्यधास्त्वम् आर्तिं व्यक्तप्राक्तनज्ञानभक्ति शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं स्वगादि परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तम् ब्रह्मेशातीर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरिकारुण्यवेग ताक्षारूढ प्रेक्षितो भूपुरस्ता हस्तीन्द्रं तं हस्तपद्मेण धृत्वा चक्रेण नक्रवर्यं व्यदारे गन्धर्वेऽस्मिन् मुक्तशबे सहस्ते त्वत्सारूप्यं प्राप्य देदीप्यतेस्मा। दीप्यते स्म एतद्वृत्तं त्वां च मां च प्रगेयो गायेत् सोऽयं भूयसे श्रेयसे स्यात् तेन सार्धं गतस्त्वं धिष्ण्यं विष्णो पाहि वाताल एष सर्वत्र गोविन्दनामसङ्गीर्तनं गोविन्दा गो